यमकृत श्री स्तुति ध्यानम् माधवो माधवावीशौ सर्वसिद्धिविहायिनौ वन्दे परस्परात्मानौ परस्परनुतिप्रियौ स्तोत्रम् गोविन्दमाधवमुकुन्द हरे मुरारे शम्भो शूलपाणे दामोदराच्युतजनार्दनवासुदेव त्याज्या भटाय इति सन्ततमामनन्ति गङ्गाधरान्धकरिपो हरनीलकण्ठ वैकुण्ठकैटभरिपो कमठाब्जपाणे भूतेशखण्डपरशो मृडचण्डिकेश त्याज्या भटाय इति सन्ततमामनन्ति विष्णोर्नृसिंहमधुसूदनचक्रपाणे गौरीपते नारायणासुरनिबर्हण नारायणासुरनिबर्हणशाङ्गपाणे त्याज्या भटाय इति सन्ततमा मनन्ति मृत्युञ्जयोऽग्रविषमे क्षणकामशत्रो श्रीकण्ठ पीतवसनाम्बुदनीलशौरे ईशानकृत्तिवसनत्रिदशैकनाथ त्याज्या भटाय इति सन्ततमा मनन्ति लक्ष्मीपते मधुरिपो पुरुषोत्तमाद्य श्रीकण्ठदिग्वसनशान्तपिनाकपाणे आनन्दकन्दधरणीधर पद्मनाभ त्याज्या भटाय इति सर्वेश्वरत्रिपुरसूदन देवदेव ब्रह्मण्यदेव गरुडध्वज शङ्कपाणे त्र्यक्षोरगाभरणबालमृगाङ्कमौळे त्याज्या भटाय इति सन्ततमा मनन्ति श्रीरामराघव रमेश्वर रावणारे प्रमथादिनाथ कपते मुरारे त्याज्या भटाय इति सन्ततमा मनन्ति शूलिङ्गिरीशरजनीशकलावतंस कंसप्रणाशन सनातनकेशिनाश भर्गत्रिनेत्र भवभूतपते पुरारे त्याज्या भटाय इति सन्ततमा गोपीपते यदुपते वसुदेवसूनो धर्म गोवर्धनोद्धरणधर्मधुरीण गोप त्याज्या भटाय इति सन्ततमा मनन्ति स्थाणो त्रिलोचन पिनाकधरः स्मरारे कमलाकर कल्मषारे विश्वेश्वरत्रिपथगाद्रजटाकलाप त्याज्या भटाय इति सन्ततमा मनन्ति अष्टोत्तराधिकशतेन सुचारुणाम्न्याम् सन्दर्भिताम् ललितरत्नकदम्बकेन सन्नामकाम् दृढगुणाम् द्विजकण्ठगाम्यः कोर्यादिमाम् स्रजमहोसंयमम् न पश्येत् इति यमकृतश्रीशिवकेशवस्तुतिः